Let us now offer our worship and gratitude in the form of puja. As puja is an activity that is done by the brain to mirror the neurological activity of the higher vertical time zones. We will now offer our devotion to the deities of Sri Rama, Sita, Lakshmana, and Hanuman, and the supreme pontiff of Hinduism, Bhagavan Sri Nityananda Paramashivam, and his deities in Kailasa's temples around the world. It's okay. No, no, even if they're not like that, you शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं ध्यायेद्भद्राद्रिवैकुण्ठरामं सीतारमान्वितं शङ्खचक्रधनुर्बाणधरं सौमित्रिसेवितं सहस्रदलपङ्कजे सकलशीतरश्मिप्रदं वराभयकराम्बुजं विमलगन्धपुष्पाम्बरं प्रसन्नवदनेक्षणं सकलदेवतारूपिणं स्मरेच्छिरसि हंसकं तदभिमानपूर्वं गुरुम् अथ धूपः ॐ दशाङ्गं गुग्गुलोपेतं सुगन्धं च सुमनोहरम् आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् श्री सीता लक्ष्मण हनुमत् समेत श्रीरामाय नमः श्री सर्वदेवदेवी स्वरूपाय भगवते श्रीनित्यानन्द परमशिवाय नमः धूपमाघ्रापयामि अथ दीपः ॐ साज्यं त्रिवर्ति संयुक्तं वह्निना योजितं मया ग्रहाणमङ्गलं दीपं त्रैलोक्यतिमिरापहम् श्री सीता लक्ष्मण हनुमत् समेत श्रीरामाय नमः श्री सर्वदेवदेवी स्वरूपाय भगवते श्रीनित्यानन्द परमशिवाय नमः दीपं सन्दर्शयामि अथ नैवेद्यम् ॐ मधुवातारिताय ते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्तोषधीः मधुनक्तमुदोषसि मधुमत्पार्थिवपुंसः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुम् अस्तु सूर्यः माध्वीर्गावो भवन्तु नः मधु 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 अमृते अमृतोद्भवे अमृतवर्षिणी अमृतं श्रावय श्रावय स्वाहा श्री सीता लक्ष्मण हनुमत् समेत श्रीरामाय नमः श्री सर्वदेवदेवी स्वरूपाय भगवते श्रीनित्यानन्द परमशिवाय नमः अमृतं महानैवेद्यं निवेदयामि नैवेद्यानन्तरमाचमनं समर्पयामि नीराजनम् ॐ साङ्ग्रहण्येष्ट्यायजते इमां जनतागुं सङ्गृह्णानीति द्वादशारत्नीरचना भवति द्वादशमासाः संवत्सरः संवत्सरमेवावरुन्धे मौञ्जी भवति ऊर्ध्वै मुञ्जाः ऊर्जमेवावरुन्धे चित्रा नक्षत्रं भवति चित्रं वा एतत्कर्म मङ्गलं गोधरेन्द्राय महनीश गुणात्मने चक्रवर्ति तनूजाय सार्वभौमाय मङ्गलम् भद्राचल निवासाय भद्राय परमात्मने जानकी प्राणनाथाय रामचन्द्राय मङ्गलम् वेद वेदान्त वेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलम् कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानीं सहितं नमामि भवं भवानीं सहितं नमामि भवं भवानीं सहितं नमामि श्री सीता लक्ष्मण हनुमत् समेत श्रीरामाय नमः श्री सर्वदेवदेवी स्वरूपाय भगवते श्रीनित्यानन्द परमशिवाय नमः कर्पूरनीराजनं सन्दर्शयामि रक्षां धारयामि शोणाद्रीशावताराय ज्योतिस्तम्भस्वरूपिणे श्रीकैलासप्रधानाय नित्यानन्दाय मङ्गलम्
तत्त्वज्ञानप्रदाताय नित्यानन्देश्वररूपिणे श्रीकैलासप्रधानाय नित्यानन्दाय मङ्गलम्। मूलप्रकृतिरूपाय परमशिवशक्तिस्वरूपिणे श्रीकैलासप्रधानाय नित्यानन्दाय मङ्गलम्। दण्डत्रिशूलहस्ताय कालकालस्वरूपिणे श्रीकैलासप्रधानाय नित्यानन्दाय मङ्गलम्। आदिपूज्याय देवाय सकृत्पूर्णत्वरूपिणे श्रीकैलासप्रधानाय नित्यानन्दाय मङ्गलम्। सर्वाभयविनाशकाय शत्रुसंहाररूपिणे श्रीकैलासप्रधानाय नित्यानन्दाय मङ्गलम्। योगभट्टाभिषिक्ताय राजसन्न्यासधारिणे श्रीकैलासप्रधानाय नित्यानन्दाय मङ्गलम्। सार्वभौमैकवत्याय राजराजार्चिताय च श्रीकैलासप्रधानाय नित्यानन्दाय मङ्गलम्। मङ्गलम् कल्पवृक्षाय मङ्गलम् ज्ञानदायिने परमशिवाय श्रीनित्यानन्देश्वराय मङ्गलम्। मङ्गलम् श्रीविद्याम्बायै मङ्गलम् कामदायिन्यै सर्वमङ्गलदात्री नित्यानन्देश्वर्यै मङ्गलम्। मङ्गलम् गुरुदेवाय मोक्षमूलाय मङ्गलम्। परमावताराय नित्यानन्दाय गुरवे मङ्गलम्। हरिः ओम् तत्सत्। सर्वम् भगवत् श्रीनित्यानन्द परमशिव पादुकार्पणमस्तु। ॐ नित्यानन्दम्।